श्री महालक्ष्मी ललिता स्तोत्रम्। ध्यानम् चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूह तेजोमयी ब्रह्मा नंदिनी हरिसुंदरी पाशांकुशेक्षुकोदंड पद्ममाला लसत्करा दृष्ट्वा तां मुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवाः ऊचुः जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे जय कल्याण निलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शांते जय श्री ललिते रमे जय श्री विजये देवी श्वरी श्रीदे जयर्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः मरुतस्तु तवोच्छ्वासां वाचस्ते श्रूयतो मताः क्रीडाते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारका कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवन दुग्धदौ प्राणायामस्तव श्वासो रसना ते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलः प्रजाः हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परां इदानीं दृश्यते ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्ये नमो नमः। सर्वशक्ते सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः। यं तन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कंभरायै सर्वविद्या भरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसी सगुणाज्ञाश्रियै नमः। नमस्तुता प्रसन्नेवं छन्दयामास सद्वरे। फलश्रुतिः श्रीलक्ष्मी उवाच स्तावका मे भविष्यन्ति श्रीयशो धर्म संभृता विद्या विनय संपन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या। भविष्यन्ति सुसम्पदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिमुक्तिं भाग्यवृद्धि मुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मा नंदिनी हरिसुंदरी पाशांकुशेक्षुकोदण्ड पद्ममाला लसत्करा। दृष्ट्वा तां मुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवाः ऊचुः जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे जय कल्याण निलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शांते जय श्री ललिते रमे जय श्री विजये देवी श्वरी श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपंकज शोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं। दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः। मरुतस्तु तवोच्छ्वासां वाचस्ते श्रूयतो मताः। क्रीडाते लोकरचना सखाते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारका कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवन दुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परां। इदानीं दृश्यते ब्राह्मी नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्ते सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरं। रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः। यं प्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कंभरायै सर्वविद्या भरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसी सगुणाज्ञाश्रियै नमः। नमस्तुता प्रसन्नेवं छन्दयामास सद्वरेः। फलश्रुतिः। श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रीयशो धर्म संभृता विद्या विनय संपन्ना निरोगा दीर्घजीविनः पुत्रमित्र कलत्राढ्या भविष्यन्ति सुसंपदः पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः भुक्तिमुक्तिं भाग्यवृद्धि मुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूह तेजोमयी ब्रह्मा नंदिनी हरिसुंदरी पाशांकुशेक्षुकोदंड पद्ममाला लसत्करा दृष्ट्वा तां मुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवाः ऊचुः जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे जय कल्याण निलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शांते जय श्री ललिते रमे जय श्री विजये देवी श्वरी श्रीदे जयर्धिदे नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपंकज शोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः मरुतस्तु तवोच्छ्वासां वाचस्ते श्रूयतो मताः क्रीडाते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारका कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवन दुग्धदौ प्राणायामस्तव श्वासो रसना ते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलः प्रजाः हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परां इदानीं दृश्यते ब्राह्मी नारायणी प्रियशंकरी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्ते सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः। यं प्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कंभरायै सर्वविद्या भरायै ते नमो नमः। जया ललिता पाञ्चाली रमातन्वै नमो नमः। पद्मावती रमाहंसी सगुणाज्ञाश्रियै नमः। नमस्तुता प्रसन्नेवं छन्दयामास सद्वरे। फलश्रुतिः श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रीयशो धर्म संभृता विद्या विनय संपन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसंपदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिमुक्तिं भाग्यवृद्धि मुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मा नंदिनी हरिसुंदरी। पाशाङ्कुशेक्षुकोदण्ड पद्ममाला लसत्करा। दृष्ट्वा तां मुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवाः ऊचुः। जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे। जय कल्याण निलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणी शान्ते जय श्री ललिते रमे। जय श्री विजये देवी श्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्ते पृथिवी मता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं। दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः। मरुतस्तु तवोच्छ्वासां वाचस्ते श्रूयतो मताः। क्रीडाते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारका कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवन दुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परां। इदानीं दृश्यते ब्राह्मी नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्ते सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरम्। रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते। जगन्मात्रे नमो नमः। वाग्विभूत्ये गुरुतन्वै महालक्ष्म्यै नमो नमः। कंभराये सर्वविद्या भराये ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसी सगुणाज्ञाश्रियै नमः। नमस्तुता प्रसन्नेवं छन्दयामास सद्वरे। फलश्रुतिः श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रीयशो धर्म संभृता विद्या विनय संपन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसंपदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिमुक्तिं भाग्यवृद्धि मुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मा नंदिनी हरिसुंदरी। पाशाङ्कुशेक्षुकोदण्ड पद्ममाला लसत्करा। दृष्ट्वा तां मुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवाः ऊचुः। जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे। जय कल्याण निलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके। जय नारायणी शान्ते जय श्री ललिते रमे। जय श्री विजये देवी श्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं। दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः। मरुतस्तु तवोच्छ्वासां वाचस्ते श्रूयतो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारका कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवन दुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परां। इदानीं दृश्यते ब्राह्मी नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्ये नमो नमः। सर्वशक्ते सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरम्। रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कंभरायै सर्वविद्या भरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसी सगुणाज्ञाश्रियै नमः। नमस्तुता प्रसन्नेवं छन्दयामास सद्वरेः। फलश्रुतिः श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रीयशो धर्म संभृता विद्या विनय संपन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसंपदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिमुक्तिं भाग्यवृद्धि मुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मा नंदिनी हरिसुंदरी। पाशांकुशेक्षुकोदण्ड पद्ममाला लसत्करा। दृष्ट्वा तां मुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवाः ऊचुः। जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे जय कल्याण निलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परात्मिके जय नारायणी शान्ते जय श्री ललिते रमे जय श्री विजये देवी श्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्ते पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं। दृशश्चन्द्रार्कदहना दिशः कर्णा भुजः सुराः। मरुतस्तु तवोच्छ्वासां वाचस्ते श्रूयतो मताः। क्रीडाते लोकरचना सखाते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारका कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवन दुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परां। इदानीं दृश्यते ब्राह्मी नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै। गजमुख्ये नमो नमः। सर्वशक्ते सर्वधात्रे महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरम्। रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हरिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कंभरायै सर्वविद्या भरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसी सगुणाज्ञाश्रियै नमः। नमस्तुता प्रसन्नेवं छन्दयामास सद्वरे। फलश्रुतिः श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रीयशो धर्म संभृता विद्या विनय संपन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसंपदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिमुक्तिं भाग्यवृद्धि मुत्तमां च लभेन्नरः।